प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्ते नमस्ते न मृडयन्त तेजन् विस्मयस्तनोद्वे स्थितं वाद्भे दधामीय त्रयम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वार्तमिव बन्धनान् मृत्योर्मुक्षीयमामृतातु ये ते सहस्रमयतं वासा मृत्योमृत्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थिरसरुद्रमा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ नग्ना विष्णो सजोषसे मा वर्धन्तु वाङ्गिरः युम्नैर्वाजेभिरागतं वाजश्च मे प्रसवश्च मे प्रकृतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे कृतिश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सवश्च मे प्राणश्च मे बाणश्च मे ज्ञानश्च मे सुश्च मे चित्तञ्च मे आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे ओजश्च मे सहश्च मे आयुश्च मे जरा च मे आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे इङ्गानि च मे स्थानि च मे परोपंश च मे शरीराणि च मे ज्यैष्ठ्यं च माधिपत्यं च मे मङ्गुश्च मे भावश्च मे मश्च मे अम्भश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रथमा च मे वृष्मा च मे द्राभया च मे वृद्धं च मे वृद्धश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे त्वशिश्च मे क्रीडा च मे मोदश्च मे गातं च मे कनिष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुतं च मे सुमतं च मे अर्धं च अर्धश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियं च मे कामश्च मे कामश्च मे सौमनसश्च